कथा आकाशः पतति। एकं वनम् अस्ति। तत्र शशकः निवसति। शशकः शयनं करोति। पर्णं पतति। शशकः भीतः भवति। शशकः धावति। शृगालः आगच्छति। शृगालभ्राता धावतु, आकाशः पतति। शशकः धावति। शृगालः अनुधावति। वानरः आगच्छति। वानरभ्राता धावतु, आकाशः पतति। भीतः शशकः धावति। शृगालः अनुधावति। वानरः अपि अनुधावति। सिंहः आगच्छति। किमर्थं धावत? सिंहभ्राता धावतु, आकाशः पतति। आकाशः पतति वा? कुत्र पतति? शशकः गच्छति। सिंहः अनुगच्छति। शशकः वृक्षं समीपम् आगच्छति। कुत्र पतति आकाशः? शशकः किमपि न वदति। सिंहः हसति। शशकः पलायनं करोति।